स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्ष्यः निलीयतेऽसौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितोऽभूः राधाभिधां तावदजातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यो विषादमापुर्भगवन्नपारं हा च्यूत हा चम्पक कर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोर इत्यादितास्त्वत् प्रवणाभिलेपुः निरीक्षितोऽयं सखिपङ्कजाक्षः पुरो ममेत्याकुलमालपन्ती त्वां भावना चक्षुषि वीक्ष्य काचित्तापं सखीनां द्विगुणी चकार त्वदात्मिकास्ता यमुनातटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वयाभियुक्तां ददृशुश्च राधाम् ततः समं ता विपिने समन्तात् तमोवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुनातटान्ते वृषं विलेपुश्च जगुर्गुणांस्ते तथा व्यथासङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वां प्रादुरासीरयि मन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं किं न चक्रुः प्रमदातिभारात् सत्वं गदात् पालय मारुतेश श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोटानिकर भगवती अम्मये शरणं नारायण अखिलगुरोर्भगवन् नमस्ते।